अथ सप्तषष्टितमोऽध्यायः। वृश्चिकराशेः विशाखनक्षत्रस्य चतुर्थचरणम्। शिव उवाच। मायापुर्या महादेवी क्षत्रियो ह्येकस तिष्ठति। स शूरश्च धनीमानी देवता अतिथिपूजकः। तस्य भार्या विशालाक्षी शतानाम्नी वराङ्गना। ब्राह्मणातिथिदेवानां पूजने चापि तत्परा। एकस्मिन् समये देवी हेमकारस्तदागतः। स च आढ्यस्वर्णसंयुक्तो हेमकारस्तदावसत्। क्षत्रियाय स्वमित्राय 100 स्वर्णस्य वैफलम् प्रदत्तं हेमकारेण चान्यत् स्वर्णं समर्पितम्। अत्रान्तरे महादेवी स्वर्णकारस्ततो मृतः दष्टः सर्पेण तीव्रेण स्वर्णकार्णमपुत्रिणम्। स्वर्णं सर्वं गृहीत्वा तु प्रभुक्तं क्षत्रियेण तत् पुत्रदारेण संयुक्तं किञ्चिद्दानेन कल्पितम्। ततो बहुगते काले तस्य मृत्युरभूत् किल। क्षत्रियस्य महादेवी सुरलोकस्ततोऽभवत्। सौख्यं सुराङ्गना सार्धं 6 वर्षप्रमाणकम्। ततः पुण्यक्षये जाते मर्त्यो भवति भामिनी। धनधान्यसमायुक्तो भार्या भवति या पुरा। न चैव कन्यका पुत्रः तस्य सुन्दर्यभूतदा। गर्भं च जायते देवी तद्गर्भपतनं भवेत्। रोगमुग्रं भवेत् देवी न सुखं जायते खलु। शान्तिं शृणु वरारोहे यतः पापक्षयो भवेत्। षडंशं च ततो देवी ब्राह्मणाय समर्पयेत्। 10 वर्णां ततो दद्यात् विप्राय विदुषे प्रिये। गायत्रीमूलमन्त्रेण 100 च कारयेत्। पक्वान्नेनैव भो देवी ब्राह्मणान् भोजयेच्छतम्। वृक्षं स्वर्णस्य वै देवी फलपुष्पसमन्वितम् दद्याद्विप्राय विदुषे फलं 10 प्रमाणकम्। सूर्यस्य पूजनं देवी रविवारे विशेषतः। एवं कृते वरारोहे शीघ्रं पुत्रश्च जायते। ज्वरस्य वैभवेन्मुक्तिः काकवन्ध्या सुतं लभेत्। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। इति 67तमोऽध्यायः।